मूकपञ्चशती पादारविन्दशतकम्। महिम्नः बन्धानं मदनपरिपन्थिप्रणयिनी प्रभुर्निर्णेतुं ते भवति यतमानोऽपि कथमः। तथापि श्रीकाञ्चीविहृतिरसिके कोऽपि मनसो विपाकस्त्वत्पादस्तुतिविधुषु जग्पालकयति माम्। गलग्राही पौरन्दरपुरवनी पल्लवरुषां धृतप्राथम्यानामरुणमहसामादिमगुरुः समिन्धे बन्धूकस्तबकसह युत्वा दिशि प्रसर्पन् कामाक्ष्याश्चरणकिरणानामरुणिमा मरालीनां यानाभ्यसनकलनामूलगुरवे दरिद्राणां त्राणव्यतिकरसुरोद्यानतरवे तमस्काण्डप्रौढिप्रकटनतिरस्कारपटवे जनोऽयं कामाक्ष्याश्चरणनलिनाय स्पृहयते वहन्ति सैन्दूरीं सरसि मवनं रामपुरी पुरन्द्री सीमन्ते कविकमलबालार्कसुषमा त्रयी सीमन्तिन्यास्तनतटनिचोलारुणपटी विभान्ति कामाक्षः पदनलिनकान्ति विजयते प्रणम्रीभूतस्य प्रणयकलहत्रस्तमनसः स्मरारातेश्चूडाव्यतिगृहमेधिहिमकरः ययो सान्यां कान्तिं वहति सुषमाभिश्चरणयो तयोर्मे कामाक्षा हृदयमततन्त्रं विहरतां ययोः पीठायन्ते विबुधमुकुटीनां पटलिका ययो सौधायन्ते स्वयमुदा यभाजो भरणितः ययोः दासायन्ते सरसिजभवाद्याश्चरणयोः तयोर्मे कामाक्षादिनमनुवरीवर्तु हृदयं नयन्ति सङ्कोचं सरसिजरुचं दिक्परिसरे सृजन्ति लौहित्यं नखकिरणचन्द्रार्धखचिता कवीन्द्राणां हृत्क्रैरवविकसनोद्योगजननी स्फुरन्ति कामाक्षाचरणरुचिसन्ध्या विजयते वीरावैर्माञ्जीरः किमपि कथयन्तीव मधुरं पुरस्तादानम्रे पुरविजयिनी स्मेरवदने वयस्येव प्रौढा शिथिलयति या प्रेमकलः प्ररोहं कामाक्ष्याः चरणयुगली सा विजयते सुपर्वस्त्रीलोलाकपरिचितं षट्पदकुलैः स्फुरल्लाक्षारागं तरुणतरणिज्योतिररुणैः मृतं कान्त्यं भोभिः विसृमरमरन्दैः सरसिजैः विधत्ते कामाक्षाः चरणयुगलं बन्धुपदवीं रजसंसर्गेऽपि स्थितमरजसामेव हृदये परं रक्तत्वेन स्थितमपि विरक्तैकशरणम् अलभ्यं मन्दानां दददपि सदा मन्दगतितां विदत्ते कामाक्षाः चरणयुगमाश्चर्यलहरीं जटलामञ्जीरस्फुरदरुणरत्नां सुनिकरैः निशिदन्ति मध्ये नखरुचिझरी गाङ्गपयासां जगत्त्राणं कर्तुं मम जननि कामाक्षि नियतम् तपश्चर्यां धत्ते तव चरणपादोजयुगली तुलाकोटिद्वन्द्वकणितभनिताभीतिवचसो विनम्रं कामाक्षी विसृमरमः पाटलितयोः क्षणं विन्यासेन क्षिपिततमसोर्मे ललितयोः
पुनीयान्मूर्धानं पुरहर पुरन्द्रीचरणयोः भवानी द्रुह्येतां भवनिबिडितेभ्यो मम मुहुः स्तमो व्यामोहेभ्यस्तव जननि कामाक्षि चरणौ ययोर्लाक्षाबिन्दुस्फुरणधरणार्दूर्जटिजटा कुटीरासोनां कं वहति वपुरेणाङ्ककलिका पवित्रीकुर्युर्नः पदतलभुवः पाटलरुचः परागास्ते पापप्रशमनधुरीणः परशिवे कनं लब्धुं येषां निजशिरसि कामाक्षि विवसा वलन्तो व्यातन्वन्त्यहमहमिकां माधवमुखाः बलाकामालाभिर्न करुचिमयीभिः परिवृते विनम्रस्वर्णारी विकचक चकालाम्बुदकुले स्फुरन्तः कामाक्षी स्फुटदलितबन्धूकसुहृदा स्तटिल्लेखायन्ते तव चरणपादोजकिरणाः सरागः सद्वेषः प्रसृमरसरोजे प्रतिदिनं निसर्गादाक्रामन् विबुधजनमूर्धानमधिकम् कथं कारं मातः कदय पदपद्मस्तव सतां नतानां कामाक्षी प्रकटयति कैवल्यसरणीं जपालक्ष्मी सोनो जनित परमज्ञाननलिनी विकासव्यासङ्गो विफलित जगज्जाड्यगरिमा मनः पूर्वाद्रिं मे तिलकयतु कामाक्षि तरसा तमस्काण्डद्रोही तव चरणपादोजरमनः नमस्कुर्मः प्रेङ्कन्मणिकटकनीलोत्पलमहः पयोधौरिङ्कद्भिर्नककिरणफेनैर्धवलिते स्फुटं कुर्वाणाय प्रबलचलदौर्व्यानलसिका वितर्कं कामाक्षा सततमरुणिम्ने चरणयोः शिवे पाशायेतामलघनीतमः कूपकुहरे दिनाधीशायेतां मम हृदयपादोजविपिने नभो मासायेतां सरसकवितारीति सरिति त्वदीयौ कामाक्षि प्रसृतकिरणौ देवि चरणौ निषक्तं श्रुत्यं ते नयनमिव सद्वृत्तरुचिरैः समज्जुष्टं शुद्धैरदरमिव रम्यैर्द्विजगणैः शिवे वक्षोजन्मद्वितयमिव मुक्ताश्रितमुमे त्वदीयं कामाक्षि प्रणतशरणं नौमि चरणं नमस्यासं सज्जन्नमुचि परिपन्दिप्रणयिनी निसर्गप्रेङ्कोलत्कुरलकुलकाला हि सबले न कच्छाया दुग्धो दधि पयसि ते वैद्रुमरुचां प्रचारं कामाक्षि प्रचुरयति पादाब्जसुषमा कदा दूरीकर्तुं कटुदुरितकाकोलजनितं महान्तं सन्तापं मदनपरिपन्दिप्रियतमे क्षणात्ते कामाक्षि त्रिभुवनपरितापहरणे पटीयां संलप्स्ये पदकमलसेवामृतरसम् ययो सान्यं रोचि सततमरुनिम्ने स्पृहयते ययोच्छान्द्रीकान्तिः परिपतति दृष्ट्वा न करुचिं ययोः पाकोद्रेकं पिपटिषति भक्त्या किसलयं प्रदिम्नः कामाक्ष्या मनसि चरणौ तौ तनुमहे जगन्नेदं नेदं परमिति परित्यज्य यतिभिः कुशाग्रीयस्वान्तैः कुशलदिशनैः सहस्रशरणौ गवेष्यं कामाक्षि ध्रुवमकृतकानां गिरिसुते
गिरामैदं पर्यं तव चरणपद्मं विजयते कृतस्नानं सहस्रामृतसरसि कामाक्षि नितरां दधानं वैसद्यं कलितरसमानन्दसुधया अलङ्कारं भूमेर्मुनिजनमनश्चिन्मय महापयोधेरन्तस्तं तव चरणरत्नं मृगयते मनोगेहे मोहोद्भवतिमिरपूर्णे मम मुहुः दरिद्राणि कुर्वन्ति दिनकरसहस्राणि किरणैः विधत्तां कामाक्षि प्रसृमरतमो वञ्चनचनः क्षणार्थं सान्निध्यं चरणमणिदीपो जननि ते कवीनां चेतो वर्णकररुचिसम्पर्कि विबुधस्रवन्ति स्रोतोवत्पटु मुखरितं हंसकरवैः दिनारम्भ श्रीवन्नियतमरुणच्छाय सुभगं मदन्तः कामाक्षा स्फुरतु पदपङ्केरुहयुगम् सदा किं सम्पर्कात् प्रकृतिकठिनैर्नाकिमुकुटैः तटैर्निहारद्रेरधिकमनुना योगी मनसा विभिन्ते सम्मोहं शिशिरयति भक्तानपि दृशाम् अदृश्यं कामाक्षि प्रकटयति ते पादयुगलम् पवित्राभ्यामम्ब प्रकृतिमृदुलाभ्यां तव शिवे पदाभ्यां कामाक्षि प्रसभमपि भूतैः सचकितैः प्रवालैरम्भोजैरपि च वनस्पाशव्रतदशाः सदैवारभ्यन्ते परिचरितनानाद्विजगणैः चिरादृश्या हंसैः कदमपि सदा हंससुलभं निरस्यन्ति जाड्य नियतजडमत्यैकशरणम् अदोषव्यासङ्गा सततमपि दोषाब्धिमलिनं पयोज कामाक्ष्याः परिहसति पादाब्जयुगली सुराणामानन्दप्रबलनतया मण्डनतया न केञ्जुज्योत्स्नाभिर्विसृमरतमः खण्डनतया पयोजश्रीद्वेषव्रतरततया त्वच्चरणयो विलासः कामाक्षि प्रकटयति नैसाकरदशां सितिं नाकान्तीनां नकरजनुषां पादनलिनाच्छवीनां सोनिम्ना तव जननि कामाक्षि नमने लभन्ते मन्दारग्रथितनवबन्धूककुसुमस्रजां सामीचीन्यं सुरपुर पुरन्द्रीकचभराः स्फुरन्मध्ये शुद्धेन ककिरणदुग्धाब्धिपयसां वहन्नब्जं चक्रधरमपि च लेकात्मकतया श्रितो मात्स्यं रूपं श्रियमपि दधानो निरुपमां त्रिधामा कामाक्षा पदनलिननाम्ना विजयते नखश्रीसन्नद्धस्तबकनिशितस्वैश्च किरणैः पिसङ्गैः कामाक्षि प्रकटितलसत्पल्लवरुचिः सतां गम्या शङ्के सकलफलदाता सुरतरुः त्वदीयः पादोऽयं तुहिनगिरिराज राजन्यतनये वषट्कुर्वन्माञ्जीरजकलकलैः कर्मलहरिहवींषि प्रोत्थण्डं ज्वलति परमज्ञानदहने महीयान् कामाक्षि स्फुटमहसि जोहोति सुधियां मनोवेद्या मातस्तव चरणयज्वागिरिसुते महामन्त्रं किञ्चिन्मणिकटकनादै मृदु जपन् क्षिपं दीक्षु स्वच्छं नकरुचिमयं भास्मनरजः नतानां कामाक्षि प्रकृतिपटुरुच्चाट्य ममता पिशाचीं पादोऽयं प्रकटयति ते मान्त्रिकदशाम् उदिते बोधेन्दौ तमसि नितरां जग्मुषि दशाम्
दरिद्रां कामाक्षी प्रकटमनुरागं विदधति सितेनाच्छाद्याङ्गं न करुचि पटेनाङ्घ्रियुगले पुरन्द्री ते मातः स्वयमभिसरत्वेव हृदयम् दिनारम्भः सम्पन्नलीनविपिनानामभिनवो विकासो वासन्तः सुखविपिकलोकस्य नियतः प्रदोषः कामाक्षी प्रकटपरमज्ञानशशिनश्च कास्ति त्वत्पादस्मरणमहिमा शैलतनये धृतच्छायं नित्यं सरसि रुहमैत्री परिचितं निधानां दीप्तीनां निखिलजगतां बोधजनकं मुमुक्षूणां मार्गप्रदनपटुकामाक्षि पदवीं पदं ते पातङ्गीं परिकलयते पर्वतसुते शनैस्तीर्वा मोहाम्बुधिमथ समारोढु मनसः क्रमात् कैवल्याख्य सुकृति सुलभां सौधवलभीं लभन्ते निःश्रेणीमिव झटति कामाक्षी चरणं पुरश्चर्याभिस्ते पुरमदनसीमन्तिनि जनाः प्रचण्डार्तिक्षोभप्रमदनकृते प्रातिभसरित्प्रवाह प्रोद्दण्डीकरन् जलदाय प्रणमताम् प्रदीपाय प्रौढे भवतमसि कामाक्षि चरणप्रसादोन्मुख्याय स्पृहयति जनोऽयं जननि ते मरुद्भिः संसेव्या सततमपि चाञ्चल्यरहिता सदारुण्यं यान्ति परिणति दरिद्रा न सुषमा गुणोत्कर्षान्माञ्जीरककलककलैस्तर्जनपटुः प्रवालं कामाक्षा परिहसति पादाब्जयुगली जगद्रक्षा दक्षा जलजरुचि शिक्षा पटुतरासुरैर्नम्या रम्या सततमभिगम्या बुधजनैः द्वयी लीलालोला श्रुतिषु सुरपालादिमुकुटीतटी सीमाधामा तव जननि कामाक्षि पदयोः गिरां दुरौ चोरौ जडिमतिमिराणां कृतजगत्परित्राणौ सोनौ मुनिहृदय लीलैकनिपुणौ न कैस्मेरौ सारौ निगमवचसां खण्डितभवग्रहोन्मादौ पादौ तव जननि कामाक्षि कलये अविश्रान्तं पङ्कं यदपि कलयन्यावकमय निरस्त्यं कामाक्षी प्रणमनजुषां पङ्कमखिलं तुलाकोटिद्वन्द्वं दददपि च गच्छन्न तुलतां गिरां मार्गं पादो गिरिवरसुते लङ्घयति ते प्रवालं सव्रीलं विपिनविवरे वेपयति या स्फुरल्लीलं बालातपमधिकबालं वदति या रुचिं सान्यां वन्द्यां विरचयति या वर्धयतु सा शिवं मे कामाक्षः पदनलिनपाटल्यलहरी किरण्योत्सारीतिं नकमुकरुचा हंसमनसां वितन्वानः प्रीतिं विकचतरुणाम्भोरुहरुचिः प्रकाशः श्रीपादस्तव जननि कामाक्षि तनुते शरत्कालप्रौढिं शशिसकलचूडप्रियतमे न काङ्कूरस्मेरद्युतिविमलगङ्गाम्भसि सुखं कृतस्नानं ज्ञानामृतममलमास्वाद्य नियतम् उदं छन्मञ्जीरस्फुरणमणिदीपे मम मनोज्ञे कामाक्षाश्चरणमणिहर्म्ये विहरताम् भवाम्बोधौ नौकां जडिमविपिने पावकसिकाममर्त्येन्द्रादीनामधिमकुटमुत्तम सकलिलां जगत्तापे ज्योत्स्नामकृतकवचः पञ्जरपुटे सुखस्त्रीं कामाक्ष मनसि कलये पादयुगलीम्
परात्मप्राकास्य प्रतिफलनचुञ्जुः प्रणमतां मनोज्ञ स्वत्पादो मणिमुकुरमुद्रां कलयते यदीयां कामाक्षि प्रकृतिमसृणासोदकदनां विधातुं चेष्टन्ते बलरिपुवधूटीकचभराः अविश्रान्तं तिष्ठन्नकृतकवचः कन्दरपुटीकुटीरान्तः प्रौढं न करुचि सटालीं प्रकटयन् प्रचण्डं कण्डत्वं नयतु मम कामाक्षि तरसा तमो वेतण्डेन्द्रं तव चरणकण्ठीरवपतिः पुरस्तात् कामाक्षि प्रचुररसमाखण्डलपुरी पुरन्द्रीण लास्यं तव ललितमालोक्य शनकैः नखश्रीभिः स्मेरा बहुवितनुते नूपुररवैश्च मत्कृत्याशङ्के चरणयुगली चाटुरचनाः सरोजं निन्दन्ति नखकिरणकर्पूरशिशिरा निषिक्ता मारारेर्मुकुटशशिरेखा हिमजलैः स्फुरन्ति कामाक्षि स्फुटरुचिमये पल्लवचये तव धत्ते मैत्रीं पदिकसुदृशापादयुगली नतानां सम्पत्तेरनवरतमाकर्षणजपः प्ररोहत् संसारप्रसरगरिमस्तम्भजनपः त्वदीयः कामाक्षि स्मरहर मनोमोहनजपः पटीयान्नः पायात् पदनलिनं मञ्जीरनिनदः वितन्विदानादे मम शिरसि कामाक्षि कृपया पदाम्भोजनन्यासं पशुपरिपृढप्राणदयिते पिबन्तो यन्मुद्रां प्रकटमुपकम्पा परिसरं दृशानानं यं ते नलिनभवनारायणमुखाः प्रणामोज्जद्ब्रह्मदारकमुकुटमन्दारकलिका विलोलल्लोलम्बप्रकरमयधूमप्रचुरिमा प्रदीप्तः पादाब्जद्युतिवितति पाटल्यलहरी कृशान् कामाक्षा मम दहतु संसारविपिनम् वलक्षश्रीदृक्षादिपशिशुसदृक्षैस्तवनकैः जिगृक्षुर्दक्षत्वं सरसिरुहभिक्षुत्वकरणे क्षणान्मे कामाक्षि क्षिपितभवसंक्षोभगरिमा वचो वैचक्षण्यं चरणयुगलीपक्ष्मलयतात् समन्तात् कामाक्षि क्षततिमिरसन्तान सुभगान् अनन्ताभिर्भाभिर्दिनमनुदिगन्तार्निर्वचयन् अहं ताया सन्ता मम जडिमदन्तावलहरिः विबिन्तां सन्ताप तव चरणचिन्तामणिरसौ दधानो भास्वत्ताममृतनिलयो लोहितवपुः विनम्राणौ सौम्ये गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषि कामाक्षि भजतां तमः केतुर्मातस्तव चरणपद्मो विजयते नयन्तीं दासत्वं नलिनभवमुख्यानसुलभप्रदानाधीनानाममरतरुदौर्भः जननीं जगज्जन्मक्षेमक्षयविदुषु कामाक्षि पदयोर्दुरीणामीष्टे करस्तव भनितुमाहो पुरुषिकां जनोऽयं सन्तप्तो जननि भवचण्डां सुकिरणैः अलप्त्वैकं शीतं कणमपि परज्ञानपयसः तमो मार्गे पान्थस्तव झटिति कामाक्षि शिशिरां पदाम्भोजच्छायं परमशिवजाये मृगयते जयत्यम्ब श्रीमन्नखकिरणचीनां सुकमयं वितानं बिभ्रान् सुरमुकुटसङ्घट्टमसृणे निजारुण्याक्षौ मास्तरनवती कामाक्षि सुलभा बुधैः संविन्नारी तव
चरणमाणिक्यभवने प्रतिमः कामाक्षी स्फुरिततरुणादित्यकिरण श्रियो मूलद्रव्यं तव चरणमन्त्रीन्द्रतनये सुरेन्द्रासमा पूरयति यदसौध्वान्तमखिलं धुनीते दिग्भागानपि च महसा पाटलयते महाभाष्यव्याख्यापटुशयनमारोपयति वा स्मरव्यापारेर्व्यापि सुननिटिलं कारयति वा विरेफानामध्यासयति सततं वादिवसतिं प्रणम्राङ्कामाक्ष्यः पदनलिनमाहात्म्यगरिमा विवेकाम्बस्सोतस्नपनपरिपाटी शिशिरिते समीभूते सहस्रस्मरण लसङ्कर्षेण वसात् सतां चेतक्षेत्रे वपति तव कामाक्षि चरण महासंवित्सत्स्य प्रकरवरबीजं गिरिसुते दधानो मन्दारस्तबकपरिपाटीं न करुचा वहन्तीप्त सोनाङ्गुलिपटलचाम्पेयकलिकाम् अशोकोल्लासं नः प्रचुरयतु कामाक्षि चरण विकासी वासन्तः समय इव ते सर्वदयिते न कांसु प्राचुर्यप्रसृममरामरालालीधवलः स्फुरन्मञ्जीरोद्यन्मरकतमहैशैवलयुतः भवत्याः कामाक्षी स्फुटचरणपाटल्यकपटो नदः सोनाभिक्यो नगपतितनूजे विजयते धुनानं पङ्कौघं परमसुलभं कण्टककुलैः विकासव्यासङ्गं विदधत पराधीनमनिशं न केन्दुज्योत्स्नाभिर्विशदरुचिकामाक्षि नितराम् असामान्यं मन्ये सरसिजमिदं ते पदयुगं करीन्द्राय द्रुह्यत्यलसगति लीलासु विमलैः पयोजैर्मात्सर्व्यं प्रकटयति कामं कलयते पदाम्भोजद्वन्द्वं तव तदपि कामाक्षि हृदयं मुनीनां शान्तानां कदमनिशमस्मै स्पृहयते निरस्तासो निम्नाचरणकिरणानां तव शिवे समिन्धाना संज्ञारुचिरचलराजन्यतनये असामर्थ्यं देनं परिभवितुमेतत्समरुच सरोजानां जाने मुकुलयति शोभां प्रतिदिनम् उपादिक्षद्दाक्ष्यं तव चरणनामा गुरुरसौ मरालानां शङ्केमसृणगतिलालित्य शरणौ अतस्ते निस्तन्द्रं नियतमयुमुना सख्यपदवि प्रपन्नं पाथोजं प्रति दधति कामाक्षि कुतुकम् तथानैः संसर्गं प्रकृतिमलिनैः षट्पदकुलैः विजाधीश श्लाघाविदुषु विदधद्भिर्मुकुलतां रजोमिस्त्रैः पद्मैर्नियतमपि कामाक्षि पदयोः विरोधस्ते युक्ते विषमशरवैरिप्रियतमे कवित्वश्रीमिश्रीकरणनिपुणौ रक्षणचनौ विपन्नानां श्रीमन्नलिन मसृणौ सोनकिरणौ मुनीन्द्राणामन्तःकरणशरणौ मन्दशरणौ मनोज्ञौ कामाक्षा दुरितहरणौ नौमि चरणा परस्मात् सर्वस्मादपि च परयोरुर्मुक्तिकरयोः नखश्रीभिर्ज्योत्स्नाकलिततुलयोस्ताम्रतलयोः निलीयो कामाक्ष्या निगमनुतयोर्नाकिनतयोः निरस्तप्रोन्मीलन्नलिनमदयोरेव पदयोः स्वभावादन्योन्यं किसलयमपीदं तव पदं म्रदिम्नासो निम्ना भगवति दधाते सदृशतां वने पूर्वस्येच्छा सततमवने किं तु जगतां
पर्यस्येत्तं भेदः स्फुरति हृदि कामाक्षि सुधियां कथं वाचालोऽपि प्रकटमणिमच्चिरनिनदैः सदैवानन्दार्थात् विरचयति वाचं यमजनान् प्रकृत्या ते सोनच्छविरपि च कामाक्षि चरणो मनीषा नैर्मल्यं कथमिव नृणां मां सलयते चलत्कृष्णावीची परिचलनपर्याकुलतया मुहुर्भ्रान्तस्तान्तः परमशिव वामाक्षि परवान् पितुर्षुः कामाक्षि प्रचरुत तरकर्माम्बुदिममुं कदाहं लप्स्येते चरणमनिसेतिं गिरिसुते विशुष्यन्त्यां प्रज्ञासरिति दुरितग्रीष्मसमयप्रभावेन क्षीणे सति मम मनः केकिनिशुचा त्वदीयः कामाक्षि स्फुरितचरणाम्भोदमहिमा नभो मासाटोपं नगपतिसुते किं न कुरुते विनम्राणां चेतो भवनबलभीसीं निचरणप्रदीपे प्राकास्यं दधति तव निर्धूततमसि असीमा कामाक्षि स्वयमलघुदुष्कर्मलहरी विजूर्णन्तीं शान्तिं सलभपरिपाटीव भजते विराजन्ती सुक्तिर्नखकिरणमुक्तामनिततेः विपत्पाथो तरिरपि नराणां प्रणमतां त्वदीयः कामाक्षि ध्रुवमलघवह्निर्भववने मुनीनां ज्ञानाग्नेररनिरय मङ्घिर्विजयते नमस्तै संसेव्य सततमपि कामाक्षि विबुधैः स्तुतो गन्धर्वस्त्रीसुललितविपञ्चीकलरवैः भवत्याभिन्दानो भवगिरिकुलं जृम्भिततमो बलद्रोही मातश्चरणपुरुहूतो विजयते वसन्तं भक्तानामपि मनसि नित्यं परिलसत् गणच्छायापूर्णं शुचिमपि नृणां तापशमनं न केन्दुज्योत्स्नाभिः शिशिरमपि पद्मोदयकरं नमामः कामाक्ष्याश्चरणमधिकाश्चर्यकरणं कवीन्द्राणां नानाभणितिगुणचित्रीकृतवचः प्रपञ्चव्यापारप्रकटनकला कौशलनिधिः अधः कुर्वन्नब्जं सनकभृगुमुखैर्मुनिजनैः नमस्याः कामाक्ष्याश्चरणपरमे श्रीविजयते भवत्याः कामाक्षि स्फुरितपदपङ्केरुहभुवां परागानां पूरैः परिहृतकलङ्कव्यतिकरैः नतानामामृष्टे हृदयमुकुरे निर्मलरुचि प्रसन्ने निःशेषं प्रतिफलति विश्वं गिरिसुते तव त्रस्तं पादात् किसलयमरण्यान्तरमगात् परं रेखारूपं कमलममुमेवाश्रितमभूत् जितानां कामाक्षि द्वितयमपि युक्तां परिभवे विदेशे वासो वा शरणगमनं वा निजरिपोः गृहीत्वा याथार्थ्यं निगमवचसां देशिककृपा कटाक्षार्कज्योतिःशमितममताबन्धतपसः यतन्ते कामाक्षि प्रतिदिवसमन्तद्दृढयुतं त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः जडानामप्यम्बस्मरणसमये त्वच्चरणयो भ्रमन्मन्दक्ष्म्याबृद्घमुखमितसिन्धुप्रतिभटाः प्रसन्नाः कामाक्षि प्रसवमधरस्पन्दनकरा भवन्ति स्वच्छन्दं प्रकृतिपरिपक्वा भनितः वहन्नप्यस्रन्तं मधुरनिनदं हंसकमसौ तमेवादः कर्तुं किमिव यतते केलिगमने भवस्त्येवानन्दं विधतदपि कामाक्षि चरणो भवत्यास्तद्रोहं भगवति किमेवं वितनुते
यदत्यन्तं तां यत्यलसगति वार्तास्वपि शिवे तदेतत् कामाक्षि प्रकृतिमृदुलं ते पदयुगम् किरीटैः सङ्घट्टं कदमिव सुरौगस्य सहते मुनीन्द्राणामास्ते मनसि च कदं सूचिनिशिते मनोरङ्गे मत्के विबुधजनसम्मोदजननी सरागव्यासङ्गं सरसमृदुसंरसुभगा मनोज्ञा कामाक्षी प्रकटयतु लास्यप्रकरणं रनन्मञ्जीरा ते चरणयुगलीनर्तकवधूः परिष्कुर्वन्मातः पशुपतिकपर्दं चरणराट् पराचारं हृत्पद्मं परमभनितीनां च मकुटं भवाक्ये पादोधौ परिहरतु कामाक्षि ममता पर हीनत्वं मे परुमुषितपादोजमहिमा प्रसूनैः सम्पर्कादमतरुणीकुन्तलभवैः अभीष्टानां दानादनिशमपि कामाक्षि नमताम् स्वसङ्गात् कं केलीप्रसवजनकत्वेन च शिवे त्रिधा दत्ते वार्ता सुरभिरिति पादो गिरिसुते महामोहस्तेन व्यतिकरभयात् पालयति यो विनिक्षिप्तं स्वस्मिन् निजजनमनोरत्नमनिशं सरागस्योद्रेकात् सततमपि कामाक्षि तरसा किमेवं पादोऽसौ किसलयरुचिं चोरयति ते सदा स्वादुङ्कारं विषयलहरीशालिकनिकां समास्वाद्य श्रान्तं हृदयसुखपोतं जननि मे कृपाजाले फाले क्षणमहिषि कामाक्षिरभसाद् गृहीत्वा रुन्धिधारस्तव पदयुगी पञ्जरपुटे धुनानं कामाक्षि स्मरणलवमात्रेण जडिमज्वरप्रौढिं गूढस्थितिनिगमनैकुञ्जकुहरे अलभ्यं सर्वेषां कतिचन लभन्ते सुकृतिनः चिरादन्विष्यन्तस्तव चरणसिद्धौषधमिदं रनन्मञ्जीराभ्यां ललितगमनाभ्यां सुकृतीनां मनोवास्तव्याभ्यां मदित तिमिराभ्यां न करुचा निधेयाभ्यां पत्या निजशिरसि कामाक्षि सततं नमस्ते पादाभ्यां नलिनमृदुलाभ्यां गिरिसुते सुरागे राकेन्दुप्रतिनिधिमुखे पर्वतसुते चिरालभ्ये भक्त्या समधनजनानां परिषदाम् मनोभृङ्गो मत्कः पदकमलयुग्मे जननि ते प्रकामं कामाक्षि त्रिपुरहर वामाक्षि रमतां शिवे संविद्रूपे शशिकला चूडप्रियतमे शनैर्गत्यागत्याजितसुरवरेभे गिरिसुते यतन्ते संतस्ते चरनलिनालानयुगले सदा बद्धं चित्तप्रमदकरियूथं दृढतरं यशसूते मातरर्मधुकवितां पक्ष्म्यलयते श्रियं दत्ते चित्ते कमपि परिपाकं प्रथयते सतां पाशग्रन्थिं शिथिलयति किं न कुरुते प्रपन्ने कामाक्ष्याः प्रणतिपरिपाटी चरणयोः मनीषां माहेन्द्रीं ककुभमिव ते कामपि दशां प्रधत्ते कामाक्ष्याश्चरणतरुणादित्यकिरणः यदीये सम्पर्के धृतरसमरन्दा कवयतां परिपाकं धत्ते परिमलवती सूक्तिनलिनी पुरामारारातिः पुरमजयदम्बस्तव शतैः प्रसन्नायां सत्यां त्वयि तुहिन् शैलेन्द्रतनये अतस्ते कामाक्षी स्फुरतु तरसा कालसमये समायाते मातर्मम मनसि पादाब्जयुगलं
पदद्वन्द्वं मन्दं गतिषु निवसन्तं हृदि सतां गिरामन्त्रे भ्रान्तं कृतकरहितानां परिबृढे जनानामानन्दं जननि जनयन्तं प्रणमतां त्वदीयं कामाक्षि प्रतिदिनमहं नौमि विमलम् इदं यः कामाक्षाश्चरणलिनस्तोत्रशतकं जपेन्नित्यं भक्त्या निखिल जगदाह्लादजनकं स विश्वेषां वन्द्यः सकलक विलोकैकतिलकः चिरं भुक्त्वा भोगान् परिणमति चिद्रूपकलया इति श्रीमूकपञ्चशतीपादारविन्दशतकं सम्पूर्णम्।